कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ अष्टपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः। दृष्ट्वा तमागतं पार्था मुकुन्दम् अखिलेश्वरं ततस्तुर्युगपदवीरा प्राणामुख्यमिवागतं। परिस्वज्याच्युतं वीरा अङ्गसङ्गहतैर्नशः सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः। युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं फाल्गुनं परिरभ्याथ यमाभ्यां चाभिवन्दितः। परमाशन आसीनं कृष्णाकृष्णमनन्दिता नवोढाव्रीडिता कंश्चित् शनैरेत्याभिवन्दत। तथैव सात्विकिः पार्थैर्पूजिताश्चाभिवन्दितः निशसादासनेन्ये च पूजिता पर्युपासत। प्रथां समागत्य कृताभिवादन स्तयातिहार्दार्दशाभिरम्बितः। आपृष्टवांस्तां कुशलं सहिष्णुषां प्रीते स्वसारं परिपृष्टबान्धवः। तमाह प्रेम वैकल्प्य रुद्रकण्ठाशुलोचना स्मरन्ती तान् बहून् क्लेशापायात्मदर्शनं। तदैव कुशलं नोऽभूत् सनाथास्ते कृता वयं ज्ञातिर्न स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया। न तेस्ति स्वपरभ्रान्तिर्विश्वस्य सुहृदात्मनः तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः। युधिष्ठिर उवाच किं न आचरितं श्रेयो न वेदाहमधीश्वर। योगेश्वराणां दुर्दर्शो यन्नो दृष्टकुमेधसाम्। इति वैवार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं जनयन्नयनानन्दम् इन्द्रप्रस्थौकशां विभुः। एकदा रथमारुह्य विजयो वानरध्वजं गाण्डीवं धनुरादाय तूणौ चाक्षयशायकौ साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं वनं बहुव्यालमगाकीर्णं प्राविशत्परवीरः। तत्राविद्यशरैर्व्याघ्रान् सूकरान् महिषान् रुरून् सर्वान् गवयान् खड्गान् हरिणा शशशल्लकान्। तान्यन्युः किङ्करा राज्ञे मेध्यान् पर्ण्युपपागते। तत्प्रीतः परिश्रान्तो बिभत्सुर्यमुनामगात्। तत्रोपस्पृश्य विशदं पीत्वा वारिमहारथौ कृष्णौ ददर्शतु कन्यां चरन्तीं चारुदर्शनां। तामासाद्यवरारोहां सुद्विजां रुचिराननां प्रपच्छ प्रेषितः सख्या फाल्गुनप्रमदोत्तमां। का त्वं कस्यासि शुश्रोणि कुतोषि किं चिकीर्षसि मन्ये त्वां पतिमिच्छन्ति सर्वं कथय शोभने। कालिन्द्युवाच अहं देवस्य सवितुर्दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममाश्रिता। नान्यं पतिं व्रणे वीर त्रिमृतेशीनिकेतनं तुष्यतां मे स भगवान् मुकुन्दो नाथ संशयः। कालिन्दीति समाख्याता वसामि यमुना जले निर्मिते भवने पित्रा यावदच्युतदर्शनं। तथा वदद्गुडाकेशो वासुदेवाय शोपितां रथमारोप्य तद्विद्वान् धर्मराजम् उपागमत्। यदैव कृष्णसन्दृष्टः पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा। भगवान् तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये खाण्डवं दातुम् अर्जुनस्यास सारथिः। सोऽग्निस्तुष्टो धनुरध्यात्
ध्याश्रवेतान् रथं नृप अर्जुनायाक्षयौ तूर्णौ वर्म चावेद्यमस्त्रभिः मयश्च मोचितो वह्निः सभां सख्य उपाहरत् यस्मिन् दुर्योधनस्यासीत् जलस्थलदशिभ्रमः स तेन समनुज्ञातः सुहद्भिश्चानुमोदितः आययौ द्वारकां भूयः सात्यकी प्रमुखैर्वृतः अथोपयेमे कालिन्दीं सुपुण्यत्वक्ष ऊर्जिते वितन्वन् परमानन्दं स्वानां परममङ्गलं विन्दानुविन्दावावन्त्यौ दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे शक्ताम्न्यषेदतां राजादिदेव्यास्तनयां मित्रविन्दां प्रतिस्वसुः प्रशय्य हृतवान् कृष्णो राजान् राज्ञां प्रपश्यतां नग्नजन्नाम कौशल्य आसीद् राजातिधार्मिकः तस्य सत्याभवत् कन्या देवी नाग्नजिती नृप नतां शेकुर्नपावोढुम् अजित्वा सप्तगोवृषान् तीक्ष्णशृङ्गान् सुदुर्धर्षान् वीरगन्धाशहान् खलान् तां श्रुत्वा वृषजल्लाभ्यां भगवान् सात्वतां पतिः जगाम कौशल्यपुरं सैन्येन महतावृतः सौ कौशलपतिप्रीतः प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिषोमला करोतु सत्या यदि मे धृतो व्रतैः यत्पादपङ्कजरज शिरसा विवर्ति शिरब्जज सगिरिश सहलोकपालैः लीलातनु स्वकृतसेतु परीप्सयेशः काले दधत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः श्रीशुक उवाच तमाह भगवान् हृष्टः कृतासनपरिग्रह मेघगम्भीरया वाचा सस्मितं कुरु नन्दन श्रीभगवान् उवाच नरेन्द्रयाञ्चा कविर्विगर्हिता राजन्यबन्धोर्निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदा वयं राजोवाच कोऽन्यस्तेऽद्यदिको नाथ कन्यावर इहेप्सितः गुणैकधाम्नो यस्याङ्गे श्रीवत्स यनपायिनी किं त्वमस्माभिः कृतपूर्वं समयशात्वतर्षभः पुंसां वीर्यपरीक्षार्थं कन्यावरपरीप्सया सप्तैते गोवृषा वीर दुर्दान्ता दुरवग्रहा एतैर्भग्नाशु बहवो भिन्नगात्रा नृपात्मजाः यदि मे निगृहीताशुत् त्वय्यैव यदुनन्दन वरो भवान् अभिमतो दुहितुर्मे श्रियपते एवं समयमाकर्ण्य दद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यगृणन् लीलयैव तान् दद्ध्वा तान् दामभीशौरेर्भग्नदर्पान् हतौजसः व्यकर्षल्लीलया बद्धान् बालो दारुमयान् यथा ततो प्रीतश्रुतां राजा ददौ कृष्णाय विस्मितः तां प्रत्यगर्णात् भगवान् विधिवत्सदशिं प्रभुः राजपत्न्यस्य दुहितुः कृष्णं लब्ध्वा प्रियं पतिं रेभिरे परमानन्दं जातश्च परमोत्सवः शङ्खभेयार्णकानेदुर् गीतवाद्यद्विजाशिषः नरा नार्य प्रमुदिता सुवासस्रग अलङ्कृताः दशधेनुसहस्राणि पारिवर्हं मदाद्विभुः युवतीनां त्रिसाहस्रं निष्कग्रीवसुवाससां नवनागसहस्राणि नागाच्छतगुणान् रथान् रथाच्छतगुणान् अश्वान् अश्वाच्छतगुणान् नरान् दम्पतिरथमारोप्य महत्याशेनया व्रतौ स्नेहप्रक्लिन्नहृदयो यापयामाश कौशलः श्रुत्वैतदुर्धुर्भूपा नयन्तं पतिकन्यकां भग्नवीर्याशु दुर्मर्षा यदुभिर्गोवृषै पुरा तानश्यतः सरव्रातान् बन्धुप्रियकृदर्जुनः
गाण्डीवी कालयामाश सिंहक्षुद्रमृगानिव पारिवर्ह्यमुपागृह्य द्वारकामेत्य सत्यया रेमे यदूनां वृषभो भगवान् देवकीसुतः श्रुतकीर्तिसुतां भद्राम् उपयेमे प्रतिश्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णसन्तर्दनादिभिः सुतां च मद्राधिपतेर्लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः ससुपर्णसुधामिव अन्यास्यैव विधां भार्या कृष्णास्यासन् सहस्रशः भौमं हत्वा तन्निरोधात् आहताश्चारुदर्शनाः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिश्रुद्बाहु नाम अष्टपञ्चाशत्तमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो